प्रिय प्रेक्षकाः नमस्ते। सम्प्रति वार्ताः श्रूयन्तां। प्रवाचकः डॉक्टर मारार्जी। सम्पूर्णमद्यनिरोधनराज्यमिति ख्यातिं प्राप्तस्य गुजरात् राज्ये प्रतिदिनं प्रति 4 निमेषम् एकं मद्यचषकं रक्षिपुरुषाः गृह्णन्ति। 24,000 वर्षे 20 लक्षं मद्यचषकानि रक्षिपुरुषैः गृह्णादीनि। अस्य मूल्यानि च 40 कोटिरूप्यकाणि च आसन्। सम्पूर्णमद्यनिरोधन गुजरात् राज्ये मद्यनिर्माणं मद्यक्रयविक्रयं च आगस्करत्वेन कल्प्यते। केरळराज्यस्य सम्पूर्णं ऋणं 6 लक्षकोटिसङ्ख्यायाम् अतिशीघ्रं धावति। अतीतवर्षे जनवरी मासस्य खाताम् अनुसृत्य ऋणबाध्यता 4.22 कोटिरूप्यकाणि आसीत्। अस्मिन् वर्षे स्वीक्रियमाणं ऋणमपि मिलित्वा एव एषा संख्या 6 लक्षं कोटिरूप्यकेषु आगच्छन्ति। अद्यतनवर्षे 40 कोटिरूप्यकाणि ऋणरूपेण सम्पादयितुं केन्द्रसर्वकारेण अनुमतिः दत्ता। धन्यवादः।